बाजस्य मे प्रसवस्य मे प्रयतिष्य मे प्रसितिष्य मे धीतिष्य मे क्रतुष्य मे स्वरस्य मे श्लोकस्य मे श्रवस्य मे श्रुतिष्य मे ज्योतिष्य मे स्वस्य मे जदनेन कल्पन्ताम् प्राणस्य मे पानस्य मे व्यानस्य मे सुष्य मे चित्तञ्च म आधीतञ्च मे वाक्स्य मे मनस्य मे चक्षुष्य मे श्रोत्रञ्च मे दक्षस्य मे बलञ्च मे जदनेन कल्पन्ताम् ओजस्य मे सहस्य म आत्मा च मे तनुष्य मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे परुगुंकि च मे शरीराणि च म आयुष्य मे जरा च मे जदनेन कल्पन्ताम् ज्येष्ठ्यं च म आधिपत्यं च मे मन्युष्य मे भामस्य मे मस्य मे भस्य मे जेमा च मे महिमा च मे बरिमा च मे प्रतिमा च मे बर्हिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जदनेन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे महश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिख्यमाडं च मे सूक्तं च मे सुकृतं च मे जदनेन कल्पन्ताम् ऋतं च मे मृतं च मे यक्ष्मं च मे नामयच्च मे जीवातुष्य मे दीर्घायुतवं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जदनेन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमस्य मे धृतिश्च मे विश्वं च मे महस्य मे संविच्च मे ज्ञात्रं च मे सोष्य मे प्रसोष्य मे क्षीरं च मे लयस्य मे जदनेन कल्पन्ताम् शं च मे मयस्य मे प्रियं च मे नुकामस्य मे कामस्य मे सौमनसस्य मे भगस्य मे द्रविणं च मे भद्रं च मे श्रेयस्य मे वशीयस्य मे जसस्य मे जदनेन कल्पन्ताम् ऊर्क्ष मे सोनृता च मे पयस्य मे रसस्य मे घृतं च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृषिश्च मे जैत्रं च म औद्भिदियं च मे जदनेन कल्पन्ताम् त्रयस्य मे रायस्य मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुजवं च मे क्षितं च मे नं च मे क्षुच्च मे जदनेन कल्पन्ताम् वित्तं च मे वेद्यं च मे भूतं च मे भविष्य च मे सुगं च मे सुपतियं च म ऋद्धं च म अरिद्धिश्च मे क्लिप्तं च मे क्लिप्तिश्च मे मतिश्च मे सोमतिश्च मे जदनेन कल्पन्ताम् व्रीहयस्य मे जवास्य मे माखाश्च मे तिलाश्च मे मुदगाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे ढवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जदनेन कल्पन्ताम् अस्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे शीशं च मे त्रपु च मे जदनेन कल्पन्ताम् अग्निश्च म आपश्च मे विरुधश्च म ओखधयश्च मे कृष्णपच्याश्च मे कृष्णपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जदनेन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इत्या च मे गतिश्च मे जदनेन कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जदनेन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे मारुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जदनेन कल्पन्ताम् पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे समाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे जदनेन कल्पन्ताम् अग्गुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे दीपतिश्च म उपागुंसश्च मेऽन्तर्जामश्च म ऐन्द्रवायवश्च मे मैत्रा वरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जदनेन कल्पन्ताम् आग्रायणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मरुत्पतीयाश्च मे निःकेवल्यश्च मे सावित्रश्च मे सारस्वतश्च मे पात्नीवतश्च मे हारियोजनश्च मे जदनेन कल्पन्ताम् सृचश्च मे चमसाश्च मे वायव्यानि च मे द्रोणकलशश्च मे ग्रावाणश्च मे धिकवणे च मे पूतवृच्च म आधवनीयश्च मे वेदिश्च मे बरेश्च मे वभृतश्च मे स्वगाकारश्च मे जदनेन कल्पन्ताम् अग्निश्च मे घर्मश्च मेऽर्कश्च मे शोर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्यौश्च मेऽङ्गुलया शकवरयो दिशश्च मे जदनेन कल्पन्ताम् व्रतं च मरितवश्च मे तपश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्ठी वे बृहद्रतं
तदन्तरे च मे जदनेन कल्पन्ताम् एका च मे तिस्रश्च मे तिस्रश्च मे पञ्च च मे पञ्च च मे सप्त च मे सप्त च मे नव च मे नव च म एकादश च म एकादश च मे त्रयोदश च मे त्रयोदश च मे पञ्चदश च मे पञ्चदश च मे सप्तदश च मे सप्तदश च मे नवदश च मे नवदश च म एकविंशतिश्च म एकविंशतिश्च मे त्रयोविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे जदनेन कल्पन्ताम् चतस्रश्च मेष्टौ च मेष्टौ च मे द्वादश च मे द्वादश च मे षोडश च मे षोडश च मे विंशतिश्च मे विंशतिश्च मे चतुर्विंशतिश्च मे चतुर्विंशतिश्च मे अष्टाविंशतिश्च मे अष्टाविंशतिश्च मे द्वात्रिंशच्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जदनेन कल्पन्ताम् त्रयविंश मे त्रयविंश मे द्वितीयवार्ष मे द्वितीयौहि च मे पञ्चाविंश मे पञ्चाविंश मे त्रिवत्सश्च मे त्रिवत्साच मे तुर्यावार्ष मे तुर्यौहि च मे जदनेन कल्पन्ताम् पशवार्ष मे पष्ठौहि च म उक्षा च मे वशा च म रिखवश मे बेहश मे नडमांश मे धेनुश्च मे जदनेन कल्पन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा क्रतवे स्वाहा बसवे स्वाहा अर्पतये स्वाहा हे मुग्धाय स्वाहा मुग्धाय वैनगुंषिनाय स्वाहा विनगुंषिन आन्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयन्तेरान्मित्राय जन्तासि यमन ऊर्जे त्वा वृष्यैत्वा प्रजानां त्वाधिपत्याय आयुर्जदनेन कल्पतां प्राणो जदनेन कल्पतां चक्षुर्जदनेन कल्पतां श्रोत्रं जदनेन कल्पतां वाग्जदनेन कल्पतां मनो जदनेन कल्पतां आत्मा जदनेन कल्पतां ब्रह्मा जदनेन कल्पतां ज्योतिर्जदनेन कल्पतां गुस्वर्जदनेन कल्पतां पृष्ठं जदनेन कल्पतां जदन्यो जदनेन कल्पतां स्तोमस्य जरुश्चरिक्षसाम च बृहच्च रथन्तरं च स्वर्देवा अगन्मामृता अभूम प्रजापतेः प्रजा अभूम वेट् स्वाहा हरिः ॐ मारीचं वाचं प्रपद्ये मनो जजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये भागोजः सहौजो मयि प्राणापानौ जन्मे छिद्रं चक्षुको हृदयस्य मनसो वातित्रण्यं बृहस्पतिर्मे तद्दधातु शन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो जो नः प्रचोदयात् कया नश्चित्र आभुवदूति सदा वृधः सखा कया सरिष्ठया वृता कस्त्वा सत्यो मदानां मगुंहिष्ठो मत्सदन्धसः दृढाचिदारुजे वसु अभिकुणः सखीनामविता चरित्रीणां मा शतं भवास्यूतिभिः कया त्वन्न ऊत्या विप्रमन्दसे बृखन्न कया स्तोत्रिभ्य आभरा इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे शञ्चतुपदे शन्नो मित्रः शम्बरुणः शन्नो भवत्वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवतागुं शन्नस्तपतु शोर्जः शन्नः कनिक्रदद्देवः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः शगुं रात्रिः प्रतिधीयताम् शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रा वरुणारातहव्या शन्न इन्द्राभूषण वाजसातौषमिन्द्रा सोमासु विताय शञ्जोः शन्नो देवीरविषय आपो भवन्तु पीतये शञ्जोरविस्रवन्तु नः स्यो न पृथिविनो भवान् ऋक्षरा निवेशनी जच्छानः शर्म सप्रताः आपो हिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवोजस्यक्षयाय जिन्वथ आपो जनयथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोखधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सा मा शान्तिरेधि धृते त्रिगुंहमां दृश्यमा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मां दृश्यहं चक्षुषा सर्वाणि भूतानि
भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते द्रिगुंहमाज्योक्ते सन्दृशिरिभ्या संयोक्ते सन्दृशिरिभ्या सम्मा नमस्ते हरसे शोचिखे नमस्ते अस्वर्षिखे अन्यांस्ते अस्मत्तपन्तुहे तजः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तनैत्नवे नमस्ते भगवन्नस्तु जतः स्वः समीहसे जतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भजन्नः पशुभ्यः सुमित्रियान आप ओखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान् द्वेष्टिजं च भजन् विक्मः तच्चक्षुर्देव हितं पुरस्तात् शुक्रमुच्चरत पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं प्रब्रवाम शरदः शतमदीनाः स्याम शरदः शतं भूयश शरदः शतात हरि ओम।